नष्टाभिमानः कालिदासः। महाकवि कालिदासस्य संस्कृतकाव्यानि प्रसिद्धानि प्रेरणाविषयानि च सन्त्येव, परन्तु तस्य व्यक्तिगतं जीवितं तुल्यरोचकम् अस्ति। तस्य जीवितस्य एकं रोचकमनुभवं पठामः। एकदा कालिदासः कुत्रापि गच्छन् आसीत्। सूर्यस्य तेजः निर्दयं कठोरञ्च। स्वेदेन लिप्तस्य कालिदासस्य तृषा जायत। जलं पातुं सोऽत्र तत्रागच्छत्, परं कुत्रापि जलं न दृष्टवान्। स व्याकुलोऽभवत्। तस्य श्रान्तौ पादौ मन्दं मन्दं गच्छन्नास्ताम्। तदानीं सहसा स एकां श्वेस्तवस्त्रधारिणीं वृद्धाम् अपश्यत्। तस्याः हस्ताभ्यां धृतं जलेन पूर्णकुम्भं दृष्ट्वा कालिदासोऽतुष्यत्। स शीघ्रं वृद्धां प्रत्यगच्छत्। कालिदासः: मातः, किञ्चित् जलं ददातु, भवत्याः पुण्यं भवेत्। वृद्धा: हे पुत्र, त्वां न जानामि, परिचयं देहि, तर्हि जलं दास्यामि। कालिदासः: अहं पथिकः, कृपया जलं ददातु। वृद्धा: त्वं पथिकः कथं भवेः? सूर्यः चन्द्रः चैव मात्रं द्वौ पथिकौ, तौ सर्वदा भ्रमन्तौ, सत्यं वद, त्वं कः? कालिदासः: अहम् अतिथिः, कृपया जलं ददातु। वृद्धा: त्वम् अतिथिः कथं भवेः? इह केवलं द्वौ अतिथिः स्तः। प्रथमं धनम् अस्ति, द्वितीयं यौवनम् अस्ति। तयोर्गमनागमनं निश्चितमस्ति। सत्यं वद, त्वं कः? इदानीं कालिदासो लुप्तपदोऽभवत्, परन्तु वृद्धायाः तर्केण तस्मिन् कश्चित् उत्साहो स्फुरत्। कालिदासः: अहं सहनशीलोऽस्मि, अधुना जलं ददातु। वृद्धा: सहनशीलौ द्वौ, प्रथमा धरा, स पापपुण्यात्मनां भारं तितीक्षते। द्वितीयो वृक्षः, फलेच्छुका जनाः तस्योपरि शिलाः क्षिपन्ति, परं स भेदभावं विना सर्वेभ्यः तस्य सर्वं ददाति। त्वं सहनशीलो न, कः त्वम्? क्रमेण वर्धमानया पिपासया कालिदासः हताशोऽभवत्। तस्मिन् क्रोधो जायत। कालिदासः: अहं हठी। वृद्धा: असत्यं, नखाः केशाश्चैव हठिनः। यद्यपि तेषां कर्तनं वारं वारं कृतं, तथापि ते शीघ्रं वर्धन्ते। सत्यं वद, त्वं कः? कालिदासस्य मनस्सन्तुलनं नष्टम्। कस्मैचित् जलायैव तर्कः आवश्यकः वा? स तामुच्चैरवदत्। कालिदासः: अहं मूर्खः। वृद्धा: त्वं मूर्खो न, मूर्खौ द्वौ। प्रथमो योग्यराजा, द्वितीयो यः पण्डितो राज्ञः प्रीत्यै असत्यं तर्कं करोति सः। इदानीं कालिदासो मूखोऽभवत्। एकया साधारणवृद्धया पराजितो भूत्वा स आश्चर्यं लज्जां चान्वभवत्। सपदि स साष्टाङ्गनमस्कारं कृत्वा वृद्धायाः चरणे स्पृशत्। अश्रुपूर्णनेत्राभ्यां स तस्याः क्षमामयाचत, जलं चापि। तत्क्षणे तस्य पुरतः वृद्धायाः स्थाने साक्षात् सरस्वती देवी तिष्ठन्त्यासीत्। शशिवर्णं तेजस्तस्याः समजायत। हसन्ती देवी एवम् अवदत्। सरस्वती देवी: हे कालिदास, उत्तिष्ठ। यद्यपि त्वं महान् कविः पण्डितः चासि, तव वचनेन अन्येषां जीवने सुप्रभावोऽपि विद्यते च, तथापि तव अहङ्कारेण तव कीर्तिर्न्यूना भवेत्। ज्ञानिनो लक्षणं तस्य ज्ञानं न, अपि तु तस्य विनयमेव। अतः अहङ्कारं मा कुरु, सदैव विद्यार्थी भव। एवमुक्त्वा पूर्णकुम्भात् जलं तस्मै दत्तवती। जलप्राप्त्या तृप्तः कालिदासः स्वमूढताम् अवगम्य च कृताञ्जल्या देवीम् अनमत्, धन्यवादं च अकरोत्।